Hare Krishna, Srimad Bhagavad Gita, Chapter 4, Transcendental Knowledge. Shri Bhagavan Uvacha Imam Vivashvate Yogam Praptavanaham Vivashvan Manavaya Praha Manoraksha Kavya Bravit Evam Parampara Praptam Imam Rajarsho Vido Sakalena Yamata Yoganastha Parantapa Saevayam Mayatedya Yoga Prapta Puratanaha Bhaktoshi me sakha cheti rahasyam hi etaduttamam अर्जुन उवाच अपरं भवतो जन्म परं जन्म विवस्वतः कथमेतद्विजानीयाम् त्वमादौ पृक्तवानिति श्रीभगवानुवाच बहूनि मे व्यतीतानि जन्मानि तव चार्जुन तान्यहं वेद सर्वाणि न त्वं वेत्थ परन्तप अजोऽपि शनव्वयात्मा भूतानामीश्वरोऽपि सन् प्रकृतिं स्वमधिष्ठाय सम्भवामि आत्ममायया यदा यदा हि धर्मस्य ग्लानिर्भवति भारत अभ्युत्थानमधर्मस्य तदात्मानं सृजाम्यहम् परित्राणाय साधूनां विनाशाय च दुष्कृतं धर्मसंस्थापनार्थाय सम्भवामि युगे युगे जन्म कर्म च मे दिव्यम् एवं यो वेति तत्त्वतः त्यक्त्वा पुनर्जन्म नैति मामेति सोऽर्जुन वित्तरागभयक्रोधा मन्मया मामुपाश्रिता बहवो ज्ञानतपसा पुत्ता मद्भावमागता ये यथा मां प्रपद्यन्ते तां तथैव भजाम्यहम् मम वर्त्मानुवर्तन्ते मनुष्या पार्थ सर्वशः साङ्ख्यन्तः कर्मणां सिद्धिं यजन्त इह देवता क्षिप्रं हि मानुषो लोके सिद्धिर्भवति कर्मजा चतुर्वर्ण्यं मया सृष्टं गुणकर्मविभागशः तस्य कर्तारम् अपि मां विद्य कर्तारमव्ययम् न मां कर्माणि निबन्धे न मे कर्मफले स्पृहा इति मां यो विजानाति कर्मभिर्न स बध्यते एवं ज्ञात्वा कर्तां कर्म पूर्वैरपि मुमुक्षुभिः कुरु कर्मैव तस्मात् त्वं पूर्वे पूर्वतरं कृतम् किं कर्म किमकर्मेति कवयोऽपि अत्र मोहिताः तत्ते कर्म प्रवक्ष्यामि यज्ञत्वा मुखसे शुभात् कर्मणो हि अपि बोधव्यं च विकर्मणः अकर्मणश्च बोधव्यं गहना कर्मणो गति कर्मण्यकर्म यः पश्येत् अकर्मणि च कर्म यः स बुद्धिमान् मनुष्येषु स युक्तः कृष्णकर्मकृत् यस्य सर्वे समारम्भा कामसङ्कल्पवर्जितां ज्ञानाग्निदग्धकर्माणं तमाहो पण्डितं बुधा त्यक्त्वा कर्मफलासङ्गं नित्यतृप्तो निराश्रयः कर्मण्याभिवृत्तोऽपि नैव किञ्चित् करोति सः निराशीर्यतचित्तात्मा त्यक्तः सर्वपरिग्रहः शरीरं केवलं कर्म कुर्वन्नाप्नोति किल्बिषम् यदृच्छालाभसन्तुष्टो द्वन्द्वातीतो विमत्सरः सिद्धौ च कृतापि न निबध्यते गतसङ्गस्य विमुक्तस्य ज्ञानावस्थितचेतसा यज्ञायाचरतः कर्म समग्रं प्रविलीयते ब्रह्मार्पणं ब्रह्महविर्ब्रह्माग्नौ ब्रह्मणाहुतं ब्रह्मैव तेन गन्तव्यं ब्रह्मकर्मसमाधिना दैवमेवापरे यज्ञं योगिनः पर्युपासते ब्रह्माग्नौ अपरे यज्ञं यज्ञेनैवोजुहाति श्रोतादीनिन्द्रियाणि अन्ये सम्यक् श्रोत्रादीनिन्द्रियाणि अन्ये सम्याग्निषु जुह्यति शब्दादीन् विषयानन्ये इन्द्रियाग्निषु जुह्यति सर्वाणीन्द्रियकर्माणि प्राणकर्माणि चापरे आत्मसंयम्य योगाग्नौ जुह्यति ज्ञानदीपिते द्रव्ययज्ञस्तपोयज्ञ योगयज्ञस्तथा परे
स्वाध्याया यज्ञाश्च तत्तयतया संसिता व्रतः आपने जुह्यति प्राणं प्राणे अपानं तथा परे प्राणपानगतिरुद्ध्वा प्राणायामपरायणः अपरे नियताहारः प्राणन् प्राणेषु जुह्यति सर्वे अपि एते यज्ञविदो यज्ञक्षपितकल्मषा यज्ञशिष्टामृतभोजो यान्ति ब्रह्म सनातनम् न्यायं लोकोऽस्त्य यज्ञस्य कुतोऽन्य कुरुषत्तम एवं बहुविधा यज्ञा वितता ब्रह्मणो मुखे कर्मजान् विदितान् सर्वान् एवं ज्ञात्वा विमोक्ष्यसे श्रेयान् द्रव्यमयाद्यज्ञान् ज्ञानयज्ञे परन्तप सर्वं कर्माखिलं पार्थ ज्ञाने परिसमाप्यते तद्वेदे प्रणिपातेन परिप्रश्नेन सेवया उपदिक्ष्यन्ते ते ज्ञानं ज्ञानिनस्तत्त्वदर्शिनः यज्ञत्वा न पुनर्मोहम् एवं यास्यसि पाण्डव येन भूतानि अशेषानि द्रक्ष्यसि आत्मन्यथो मयि अपि चेतसि पापेभ्यः सर्वेभ्यः पापकृत्तमः सर्वं ज्ञानप्लवेनैव वृजिनं सन्तरिष्यसि यथेदांसि समिद्धोऽग्निर्भस्मसात् कुरुते अर्जुन ज्ञानाग्निः सर्वकर्माणि भस्मसात् कुरुते तथा न हि ज्ञानेन सदृशं पवित्रमिह विद्यते तत्स्वयं योगसंसिद्धः कालेनात्मनि विन्दति श्रद्धावान् लभते ज्ञानं तत्परां यतीन्द्रियः ज्ञानं लब्ध्वा परां शान्तिम् अचिरेणाधिगच्छति अज्ञश्चाश्रद्धधानाश्च संशयात्मा विनश्यति न्यायं लोकोऽस्ति न परो न सुखं संशयात्मनः योगशून्यस्तकर्माणं ज्ञानसञ्चिह्नं संशय आत्मवन्तं न कर्माणि निबध्नन्ति धनञ्जय तस्मादज्ञानसम्भूतं हृत्स्थं ज्ञानाशिनात्मनः छित्त्वैनं संशयं योगम् आतिष्ठ भारत। हरे कृष्ण।